भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुकुङ्करणे मूढजहीहि धनागमतृष्णां कुरु सद्बुद्धिं मनसि वितृष्णाम् यल्लभसे निजकर्मोपातं वित्तं तेन विनोदय चित्तं नारीस्तनभरनाभिदेशं दृष्ट्वा मागामोहावेशम् एतन्मांसवसादिविकारं मनसि विचिन्तय वारं वारं नलिनीदळगतजलमतितरलम् तद्वज्जीवितमतिशचपलं विद्धिव्याध्यविभिमानग्रस्तं लोकं शोकहतं च समस्तम् यावद्वित्तोपार्जनसक्तस्तावन्नि रक्तः पश्चाज्जीवति जर्जर वार्तां कोऽपि न पृच्छति गेहे यावत् पवनो निवसति देहे तावत् कुशलं गेहे गतवती वायौ देहापाये भार्या बिभ्यति तस्मिन् काये बालास्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परे ब्रह्मणि कोऽपि न का ते कस्ते पुत्रः संसारोऽयमतीव विचित्रः कस्य त्वं कः कुत आयातस्तत्त्वं चिन्तय यदिदं भ्रान्तः सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वं निर्मोहत्वे निश्चलतत्वं निश्चलतत्त्वे जीवन्मुक्तिः भज गोविन्दं भजगोविन्दं गोविन्दं भज मूढमते वयसि गते कः कामविकारः शुष्के नीरेकः कासारः क्षीणे वित्ते कः परिवारो ज्ञाते तत्त्वे कः संसारः मा कुरु धनजनयौवनगर्वं हरति निमेषात्कालः सर्वं मायामयमिदमखिलं हित्वा ब्रह्मपदं त्वं प्रविश विदित्वा दिनयामिन्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालक्रीडति गच्छत्यायुस्तदपि न मुचं क्याशा वायुः काले काते कान्ता धनगतचिन्ता वातुल किं तव नास्ति नियन्ता त्रिजगति सज्जनसङ्गतिरेका भवति भवार्णतरणे नौका मुंडी लुञ्चितकेशः काषायाम्बरबहु कृतवेशः पश्यन्नपि च न पश्यति मूढो हृदरनिमित्तं बहुकृतवेषः अङ्गं गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डम् अग्रे वह्निः पृष्ठे भानु रात्रौ चुबुकसमर्पितजानुः करतलभिक्षस्तरुतलवासस्तदपि न मुञ्च त्याशापाशः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कुरुते गङ्गासागरगमनं प्रतिपरपालनमधवादानम् ज्ञानविहीनः सर्वमतेना मुक्तिं न भजति जन्मशतेन सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रहभोगत्यागः कस्य सुखं न करोति विरागः योगरतो भो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चेत्तं नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिदधीता गङ्गाजलवकणिका पीता सकृदपि येन मुरारिसमर्चा क्रियते तस्यायमेन न चर्चा पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते रद्ध्याकर्पटविरचितकण्ठः पुण्यापुण्यविवर्जितपन्थः योगी योगनियोजितचित्तो रमते बालोन्मत्तव कस्त्वं कोऽहं कुत आयातः कामे जननि को मे तातः इति परिभावयव सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारम् त्वयि मयि चान्यत्रैको विष्णुर्यध्वं कुप्यसि मय्यसविष्णुः सर्वस्मिन्नपि पश्यात्मानं सर्वत्रोऽस्तृचभेदा ज्ञानम् शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ भव समचित्तः सर्वत्र त्वम् चिराद्यति विष्णुत्वं। कामं क्रोधं लोभं मोहं त्यक्त्वात्मानं भावयकोऽहम् आत्मज्ञानविहीना मूढास्ते पच्यन्ते नरकनिगूढाः ज्ञेयं गीता नामसहस्रं ध्येयं श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तम् देयं दीनजनाय च वित्तं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सुखतः क्रियते रामा भोगः पश्चाद्धं तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम् अर्धमनर्धं भावय नित्यं नास्ति ततः सुकलेशः सत्यं पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्यसमेतसमाधिविधानम् कुर्ववधानं महदवधानं गुरुचरणाम्बुजनिर्भरभक्तः संसारदचिराद्भवमुक्तः सेन्द्रियमानसनियमादेवा द्रक्ष्यसि निजहृदयस्थं देवं भज गोविन्दं भजगोविन्दं गोविन्दं भज मूढमते सम्प्राप्ते सन्निहिते काले नहि नहि रक्षति डुक्रुङ्करणे